ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे वयं भवामः। अस्य प्रकरणस्य तृतीयः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः अनचि च इति सूत्रं पठितं। तत्र अचः परस्य यरो द्वे वा स्तः न तु अचि इति सूत्रार्थः कृतः। सुधय उपास्य इति स्थितौ धकारस्य द्वित्वं विहितं। तत्र च अनचि इत्यत्र यः नै तेन उच्यते यः प्रतिषेधः सः प्रतिषेधः वस्तुतः द्विविधः भवति, पर्युदासप्रतिषेधः प्रसज्यप्रतिषेधः। परन्तु अत्र सदृग्राही नाम सदृशस्य ग्राहको वा तत्र पर्युदासप्रतिषेधः न स्वीक्रियते, अपि तु प्रसज्यप्रतिषेधः एव स्वीक्रियते, येन हलिपरतः वा अथवा परतः किमपि वा अथवा परतः किमपि नास्ति चेदपि रामात् इत्यादिषु अपि अचः परस्य यरः द्वित्वं यथा स्यात्। तेन रामात् इत्यादिषु तु द्वित्वं सिद्ध्यत्येव, परन्तु हलिपरतः अपि द्वित्वं भवत्येव। नाम हलिपरतः अथवा एवं वक्तव्यं, हलिपरतः तु द्वित्वं सिद्ध्यत्येव, परन्तु परतः हल् नास्ति यदि किमपि नास्ति यदि तर्हि अपि अचः परस्य यरः द्वित्वं सिद्ध्यत्येव। पर्युदासे स्वीकारे तु तत्र हल् परतः अपेक्षितः एव, तदा एव द्वित्वम्, अन्यथा न। तथा चेत् रामात् त् इति अन्ते विद्यमानस्य तकारस्य द्वित्वं कथं स्यात्? न स्यात्। अतः तत्र युक्त्या एतादृशः अर्थः अस्माभिः स्वीकृतः। तत्र प्रसज्ये प्रतिषेधे स्वीकृते तु समासापत्तिः, अतः तत्र असमर्थसमासाश्रयणम् अपि श्रुतम् अस्माभिः। विशेषेण तु तस्य स्पष्टता समर्थः पदविधिः इत्यत्र भविष्यति इति उक्तमेव। अथवा असूर्यं पश्याः इत्यादीनां प्रयोगाणां साधनसमये भविष्यति अग्रे इत्यपि उक्तमेव। एवं किल? ततः अग्रे इदानीं स्थानिवद्भावविधायकस्य अतिदेशसूत्रस्य अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति यद् उच्यते किल, तत्र अतिदेशविधायकस्य सूत्रस्य स्थानिवदादेशो नल्विधौ इति सूत्रस्य अस्माभिः अवतरणिकारूपेण कश्चन पक्षः अथवा पूर्वपक्षः अथवा अवतरणिकारूपः कश्चन पक्षः श्रुतः। नाम सः पक्षः कः? नाम सुधय उपास्यः इत्यत्र द्वित्वं न स्यात् यदि आदेशः यः वर्तते, नाम इ इति इत्यस्य स्थाने कृतः यः य इति आदेशः सः यदि स्थानिवत् स्यात्। स्थानम् अस्य अस्ति इति स्थानी, स्थानञ्च प्रसङ्गः इति अस्माभिः पूर्वं विस्तरेण पठितम्। एवं किल? नाम यस्य निवर्तनं भवति तत् स्थानी, यः च निवर्तनं करोति, यः तस्य स्थाने आगत्य तिष्ठति सः आदेशः इति अस्माकं स्पष्टता काचित् अस्ति एव बुद्धौ। अतः अत्रापि यः वर्तते य इति आदेशः, सः आदेशः स्थानिवत् यदि स्यात् तर्हि स्थानी अस्ति अच् अर्थात् स्वरः, तस्य अच् धर्मः अपि अस्मिन् यकारे प्रविष्टः स्यात् अतिदेशबलात्, स्थानिवद्भावात्।
तर्हि अच् धर्मः यदि यकारे प्रविष्टः तर्हि एषः यकारः अधुना द्रष्टुं व्यञ्जनरूपः एव यरूपः एव नाम व्यञ्जनरूपः एव, परन्तु सः तस्मिन् स्वरधर्मप्रवेशात् सः स्वरः इदानीं सम्पद्यते। स्वरः यदि सम्पद्यते तर्हि अच् अस्ति सः य अधुना अच् यदि अस्ति तर्हि अनचि च इत्यनेन द्वित्वं न स्यात्। कुतः? यतः परतः अच् लभ्यते खलु। य इदानीं स्थानिवद्भावद्वारा नाम ईधर्मस्य अस्मिन् अध्यारोपद्वारा इदानीम् एषः यवर्णः यः वर्तते सः यवर्णः अच् सम्पन्नः, एवं किल। अच् सम्पन्नश्चेत् तर्हि अच् परतः तु अनचि च इत्यनेन द्वित्वं न भवति। तदर्थं परतः हल् वा अथवा किमपि न स्यात् इति वा अस्माभिः पठितं। परन्तु यकारे अच् धर्मारोपेण अत्र एषः अत्र नाम धकारस्य द्वित्वं न स्यात् इति आशङ्क्यते। तथा चेत् धकारस्य द्वित्वं न यदि स्यात् तर्हि द्विधकारयुक्तं शुद्ध्युपास्यः इति रूपं न स्यात्, यच्च अस्माभिः अग्रे साधनीयं वर्तते इत्यर्थः। एवं किल। अतः तत्र किमुक्तं नाम ननु सूधय इत्यत्र ईकारस्थानिकस्य यकारस्य स्थानिवद्भावेन अच्त्वात् अच्परकत्वात् कथं धकारस्य द्वित्वमिति शङ्कां हृदि निधाय तस्य स्थानिवद्भावप्रापकं सूत्रम् आह। नाम आदौ नाम एषा शङ्का युज्येत कदा? यदि तादृशं किमपि विधानम् अस्ति तर्हि एव खलु। स्थानिवद्भावस्य विधानं क्वापि अस्ति तर्हि एव एषा शङ्का युज्येत वा न वा? अथवा मनसा एव परिकल्प्य भवता उच्यते यत् स्थानिवद्भावं यदि प्राप्नुयात् कः आदेशः, आदेशः कः यकारः, तदा नाम तस्मिन् अच्त्वस्य प्रवेशात् अनचि च इत्यनेन द्वित्वं न स्यात्। कुतः? यकारे अच् धर्मस्य अध्यारोपात् अथवा अच् धर्मस्य प्रवेशात् अथवा अच्त्वात्, यकारस्य अच्त्वात् इति भवता मनसा परिकल्प्य उच्यते वा अथवा किमपि विधानमपि अस्ति वा इति चेत् अस्ति भोः, विधानम् अस्ति एव। तत्र स्थानिवद्भावविधायकं सूत्रमेव वर्तते, एवं किल। अस्तु, तर्हि तत् सूत्रं किम् इति चेत् तदुच्यते। सूत्रमाह नाम स्थानिवद्भाव प्रापकं सूत्रमाह। सूत्रं वर्तते स्थानिवदादेशो नल्विधौ इति। प्रथमाध्यायः अस्ति, प्रथमः पादः वर्तते, षट्पञ्चाशम् इदं सूत्रं भवति। समीचीनं। सूत्रस्य पदच्छेदः द्रष्टव्यः। स्थानिवत् इति प्रथमं पदम् अव्ययरूपं, वतिप्रत्ययान्तं तद् वक्ष्यते अग्रे। केन वतिप्रत्ययः अस्ति तत्सर्वं वदिष्यति स्वयमेव। तेन तुल्यं क्रिया चेद्वतिः इति भवति, तेन भवति, तद् व्याख्यात्रापि कथयिष्यते। वतिप्रत्ययान्त वति इत्यस्य वत् इति अवशिष्यते। रामेण तुल्यं रामवत्, कृष्णेन तुल्यं कृष्णवत्, पुरुषेण तुल्यं पुरुषवत् इत्यादि वतिप्रत्ययानि यानि शब्दस्वरूपाणि तानि सर्वाणि अपि अव्ययानि भवन्ति। कथं च एतेषाम् अव्ययत्वं भवति इति सर्वम् अग्रे पठिष्यते, एवं खलु। अपि च इदमपि वक्तव्यं, स्थानिवदादेशो नल्विधौ इति सूत्रारम्भादेव अस्माकम् अस्य प्रकरणस्य अच्सन्धिप्रकरणस्य चतुर्थः पाठः अपि आरब्धः भवति। अस्तु, तर्हि प्रकृते अत्र स्थानिवत् इति प्रथमं पदं यद्वर्तते तत्प्रथमं पदम् अव्ययं वर्तते इति अस्माकं स्पष्टता जाता। समीचीनं। तर्हि तत्र द्वितीयं पदं पश्यन्तु, आदेशः इति वर्तते। आदेश इति अकारान्तस्य शब्दस्य प्रथमाविभक्तेः एकवचने आदेशः इति पदं भवति। तृतीयं पदं किं वर्तते? अनल्विधौ इति। तृतीयं पदं वर्तते अनल्विधौ। तच्च अनल्विधि इति शब्दस्य सप्तमीविभक्तेः एकवचने भवति, एवं खलु। तत्र स्थानिवत् इत्यत्र तु व्युत्पत्तिः उक्ता एव। स्थानिना तुल्यं स्थानिवत् अथवा स्थानिना तुल्यः स्थानिवत् भवति।
अनल्विधौ इत्यत्र विग्रहः भवति, विग्रहः सम्भवति। नाम समस्तपदं तद् किम् अनल्विधौ इति। तत्र अल्विधौ इति अर्थानुरोधात् चतुर्विधः समासः अथवा चतुर्विधः विग्रहः अत्र सम्भवति। तञ्चतुर्विधं विग्रहम् अग्रे मूले व्याख्याता स्वयमेव कथयिष्यति। तत्र अलः परस्य विधिः, अल्विधिः। यद्यपि न अल्विधिः अनल्विधिः, तस्मिन् अनल्विधिः एवं रीत्या प्रधानः विग्रहः अत्र सम्भवति, परन्तु अल्विधिः इत्यत्रापि विग्रहः अत्र वक्ष्यते अग्रे। कथं सः विग्रहः वक्ष्यते तत् शृण्वन्तु आदौ। अलाविधिः अल्विधिः इति तृतीया तत्पुरुषरूपेण अपि अत्र विग्रहः भवति। तदनन्तरं नञ् तत्पुरुषः, न विधिः न अल्विधिः अनल्विधिः, तस्मिन् अनल्विधौ इति। एवं पञ्चम्यन्ततया अपि विग्रहः सम्भवति। अलः विधिः, अलः इति पञ्चमी विभक्तेः एकवचनं, कस्य शब्दस्य? अल् इति शब्दस्य। अलः विधिः अल्विधिः, न अल्विधिः अनल्विधिः, तस्मिन् अनल्विधिः। समीचीनम्। एवमेव षष्ठ्यन्ततया अपि अत्र विग्रहः सम्भवति। कथम्? अलः विधिः अल्विधिः, यतः पञ्चम्यां षष्ठ्यां च समानमेव रूपं भवति अलः इति। एवं षष्ठ्यां तत्र अलः विधिः अल्विधिः, न अल्विधिः अनल्विधिः, तस्मिन् अनल्विधौ इति। नाम अत्र न अल्विधिः इति नञ्तत्पुरुषसमासः यद्यपि वर्तते, परन्तु तस्मिन् नञ्तत्पुरुषे अपि भिन्नाः भिन्नाः समासाः, भिन्नाः भिन्नाः विग्रहाः सम्भवन्ति इति इत्यर्थः। तृतीयः विग्रहः अत्र सप्तम्यन्ततया अपि सम्भवति। अलाविधिः इति तृतीयान्ततया विगृहीतं खलु। द्वितीयः विग्रहः अलः परस्य विधिः इति, नाम अलः विधिः इति पञ्चम्यन्ततया विगृहीतं। षष्ठ्यन्ततया अपि विग्रहः दर्शितः, अलः विधिः अल्विधिः। सप्तम्यन्ततया अपि विग्रहः सम्भवति। कथम्? अलिविधिः अल्विधिः, न अल्विधिः अनल्विधिः, तस्मिन् अनल्विधौ इति। एवं चतुर्धः अत्र विग्रहाः सम्भवन्ति। प्रधानः विग्रहस्तु समानः एव। कः? न अल्विधिः अनल्विधिः, तस्मिन् अनल्विधौ इति। परन्तु अल्विधिः इत्यत्र चतुर्धः विग्रहाः सम्भवन्ति इत्यर्थः। अलाविधिः अलः विधिः अलः विधिः अलिविधिः अग्रे वक्ष्यते। सर्वस्यापि एकमेकम् उदाहरणमपि दास्यते। एवं किल? अल् च अत्र वर्णपर्यायः, नाम एकः वर्णः अत्र अल् शब्देन स्वीक्रियते, तदपि वक्ष्यते अग्रे। अस्तु। एवञ्च अनल्विधिः इत्यस्य विग्रहः ज्ञातः। अतीव अवधानेन अस्य विग्रहः ज्ञातव्यः अस्माभिः। सद्यः श्रुतं, सामान्येन श्रुतं, यतः पदपरिचयः कार्यमाणः वर्तते, अतः विशेषेण तु व्याख्याने अत्र अस्माभिः पठनीयं वर्तते। समीचीनम्। तर्हि तत्र सूत्रार्थं प्रति अस्माभिः गन्तव्यमस्ति। तत्र व्याख्याता किं किं कथयन्नस्ति तत्सर्वं द्रष्टव्यम् अस्ति। यद्यपि सूत्रार्थं यावत् तु तत्र गन्तुं तत्र बहवः विचाराः पूर्वं व्याख्यात्रा कथयिष्यन्ते। अतः सद्यः अहं व्याख्यायां प्रवेशात् पूर्वमेव सूत्रार्थं किञ्चित् सामान्येन अत्र उक्त्वा बोधयित्वा, नाम सूत्रार्थसमन्वयनं कृत्वा एकम् उदाहरणञ्च आदाय ततः व्याख्यायां प्रवेक्ष्यामि, भवतां श्रोतॄणां येन सरलता काचित् स्यात्। अतः सामान्येन आदौ मूले एव सूत्रार्थं पश्यन्तु। किमुक्तम्? आदेशः स्थानिवत् स्यात्। एवं खलु। नाम एतत् सूत्रं
स्थानिवद्भावस्य विधायकं सूत्रमपि वर्तते, स्थानिवद्भावस्य निषेधविधायकमपि इदं सूत्रं वर्तते। नाम स्थानिवद्भावस्य प्रवृत्तिः अपि एतेन दर्शयते, परन्तु क्वच स्थानिवद्भावः क्व न भवति इत्यपि एतेन उच्यमानम् अस्ति। एवं किल। तर्हि तत्र स्थानिवद्भावस्य अत्र उदाहरणम् आदौ वयं द्रक्ष्यामः, ततः परं तस्य निषेधस्य अपि उदाहरणम् एकं द्रक्ष्यामः। किमुच्यते? आदेशः स्थानिवत् स्यात् इति उच्यते। आदेशः यः वर्तते सः स्थानिवत् भवति इति चेत् यद् उदाहरणम् अस्माभिः तत्र आरब्धं वर्तते तदपि तत्र अन्तर्भवति। वस्तुतः अस्माभिः यद् उदाहरणं स्वीकृतं वर्तते सुध्युपास्यः इति, तत्रैव अस्य सूत्रस्य प्रवृत्तिः अपि भवति। प्रवृत्तिः निवृत्तिश्च, प्राप्तिः निवृत्तिश्च भवति। नाम स्थानिवद्भावः यः वर्तते तस्य स्थानिवद्भावस्य प्राप्तिः एतेन सूत्रेण, निवृत्तिः अपि एतेन सूत्रेण भवति। तद् सूत्रार्थं पश्यन्तु। सूत्रार्थः कथं कथम् आयातः, कथं कथं लब्धः, तत्सर्वं व्याख्यायां चर्चयिष्यते। सामान्येन सूत्रार्थं पश्यन्तु। आदेशः स्थानिवत् स्यात्, सूत्रे एव उक्तं, मूलसूत्रे एव उक्तं। किं? स्थानिवत् आदेशः। कः अर्थः? नाम आदेशः स्थानिवत् स्यात् इत्यर्थः। तर्हि अस्माकं सविधे कः, नाम अस्माभिः स्वीकृते उदाहरणे कः आदेशः, कश्च स्थानी इति चेत् आदेशः य, स्थानी इ, सः आदेशः स्थानिवत् स्यात् इति। नाम य इति ईवत् स्यात् इति। तर्हि यः वर्तते व्यञ्जनरूपः वर्णः, सः ईवत् स्यात्। नाम इ इति अच् रूपः वर्णः, नाम स्वरवत् स्यात् इत्यर्थः। एवं खलु। तर्हि एषः य इति स्वरवत् भवति इत्यर्थः। तर्हि स्वरधर्मः अस्मिन् प्रविशति यकारे इत्यर्थः। एवं किल। तर्हि एषः य यदि ईवत् जातः तर्हि एषः य स्वरवत् जातः। नाम स्वरः सम्पन्नः एषः अधुना। स्वरः सम्पन्नः तर्हि एषः अच् अस्ति अधुना। अच् अस्ति यदि, तर्हि अनचि च इत्यनेन द्वित्वं कथं स्यात्? न वा? न स्यात् खलु। एवं खलु। तर्हि तत्र निषेधः अपि उच्यते। किम्? अनल्विधौ। अग्रे पश्यन्तु। न तु स्थाने अलाश्रयविधौ। एवं खलु। नाम स्थानीरूपी यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति इत्यर्थः। एवं खलु। अल्विधौ, न अल्विधौ इत्यर्थः। अल्विधौ नाम अलम् आश्रित्य यत्र विधिः क्रियमाणः वर्तते तत्र न। नाम स्थानी यः अत्र अल् वर्तते, नाम एकवर्णपर्यायः यत्र वर्तते स्थानी, तत्र स्थानिवद्भावः न भवति इति। अत्र वयं पश्यामः, इ इति एकः एव वर्णः वर्तते। अवधानेन अत्र श्रोतव्यं। न तु स्थान्यलाश्रयविधौ इति। नाम स्थानी यः वर्तते एकः अल्, सः आश्रयः यत्र वर्तते कस्मिंश्चित् विधौ, तत्र स्थानिवद्भावः न भवति इति। अपि च अल्विधौ इत्यत्र अल् इत्यनेन एकः एव अल् गृह्यते इत्यपि स्मरन्तु सम्यक्तया। अल्विधौ इत्यत्र अल् यः वर्तते तेन एकः एव अल् गृह्यते। अल् नाम वर्णपर्यायः, एकः वर्णः तत्र गृह्यते। तद् वक्ष्यते अग्रे, व्याख्यायामपि स्फुटीकरिष्यते। अभिप्रायः एषः। नाम आदेशः स्थानिवत् भवतु सत्यम् उच्यते, परन्तु कदा न भवतु इति चेत् यदा एषः आदेशः कस्यचित् एकस्य एव वर्णस्य स्थाने प्रवृत्तः भवति। एकः अत्र
यः वर्णः वर्तते स्थानीयरूपः सः कः? सः ई इति वर्तते। अतः ई इत्यस्य नाम ई इति एकस्य एव अलः स्थाने यदा यणविधिः जातः वर्तते तत्र स्थानिवद्भावः न भवति। एवं खलु? तर्हि अत्र यः ई वर्णः वर्तते सः वर्णः एकः एव वर्तते, अर्थात् तत्र अल्विधिः वर्तते। अल्विधौ नाम स्थानीयरूपः यः अल् सः यदा एकः एव अल् भवति तम् आश्रित्य यत्र विधिः जायमानः वर्तते। कः विधिः अत्र जातः वर्तते? जायमानः अथवा जातः भवति। कः विधिः? यणविधिः जातः वर्तते। तर्हि सः आदेशः स्थानिवत् न भवति इति। एवं खलु? अतः अत्र स्थानिवद्भावम् आश्रित्य नाम स्थानिवद्भावम् एव न प्राप्नोति। कः? य इति आदेशः। स्थानिवद्भावम् एव यदि न प्राप्नोति तर्हि अत्र यकारे ईधर्मारोपः अपि न भवति। यकारे ईकः स्वरः, यकारे स्वरत्वम् अर्थात् अच्त्वं यदि न प्रविशति तर्हि द्वित्वमपि भवत्येव। नाम य इति यदा स्वरः एव न भवति नाम अच्त्वम् एव न प्राप्नोति नाम ईवर्णत्वम् एव न प्राप्नोति यदा, तदा अत्र द्वित्वमपि भवत्येव सुधध य इति। एवं खलु? नाम सूत्रे विधानद्वयम् अस्ति, तद् अवगन्तव्यं सम्यक्तया। आदेशः स्थानिवद् भवति इति एकः विचारः तत्र वर्तते। एवं खलु? अनल्विधौ, परन्तु अल्विधौ तु न। नाम एकम् अलरूपं स्थानिनम् आश्रित्य यत्र आदेशः प्रवृत्तः वर्तते तत्र स्थानिवद्भावः न भवति। तत्र आदेशः स्थानिवद् न भवति इति अभिप्रायः वर्तते, न तु स्थान्यलाश्रयविधौ इत्यस्य। स्थानीयः अल् तमाश्रित्य यत्र अल्विधिः नाम ई इत्यस्य स्थाने य इति आदेशरूपः विधिः यत्र प्रवृत्तः वर्तते तत्र स्थानिवद्भावः न भवति इत्यर्थः। तर्हि भवतां मनसि इदानीं शङ्का अपि स्यात् अथवा जिज्ञासा स्यात् यत् आदेशः यदि नाम आदेशः स्थानिवद् भवति इति यद् उच्यते तर्हि ततः परं तस्य निषेधः अपि यदा क्रियमाणः वर्तते तर्हि स्थानिवद्भावस्य विधानस्य प्रयोजनं किम् इति जिज्ञासा स्यात् वा न वा? एवं किल? नाम आदेशः स्थानिवद् भवतु इति उच्यते, पुनः तस्य निषेधः अपि उच्यते। किं नाम? न तु स्थान्यलाश्रयविधौ नाम अल्विधौ न, सूत्रे मूले एव पश्यन्तु, न अल्विधौ न इति। नाम अल्विधौ स्थानिवद्भावः न भवति इति उच्यते। तर्हि स्थानिवद्भावस्य प्रयोजनं किं? तर्हि प्रयोजनम् इदम् अस्ति, यत्र अल्विधिः नास्ति नाम अलम् आश्रित्य यत्र विधिः नास्ति नाम एकं वर्णम् आश्रित्य यत्र विधिः नास्ति तत्र तु स्थानिवद्भावः भवतु एव इति। एतदर्थं तत्र स्थानिवद्भावविधानम् अस्ति। नाम आदेशः स्थानिवद् भवतु इति विधानम् एतदर्थं वर्तते, न वा? यत्र तु अल्विधिः वर्तते नाम स्थान्यलाश्रयम् आदाय नाम स्थाने यत्र एकः अल्रूपः वर्तते तस्य स्थाने यत्र आदेशः विहितः वर्तते तत्र तु स्थानिवद्भावः नापेक्षितः। आम्, यत्र अल्विधिः नास्ति नाम एकमेव अल्म् आदाय यत्र विधिः न जातः वर्तते तत्र तु स्थानिवद्भावः अपेक्षितः एव, नितान्तम् अपेक्षितः। एवं किल? तत्र आदेशः स्थानिवत् स्यात् इत्यस्य उदाहरणमादौ वदामि एकं, यद्यपि इदमपि अस्ति अत्र, परन्तु नाम एतस्य चारितार्थ्यं क्व
इति वदामि। नाम यद्यपि अत्र तु स्थानिवद्भावस्य प्राप्तिः अस्ति तावदेव, तस्य निषेधः उच्यते। क्व? सूधय उपास्यः इत्यत्र। एवं किल? अस्य प्राप्तिस्थलं वदामि, नाम प्रयोजनं वदामि। आदेशः स्थानिवत् स्यात् इत्यस्य प्रयोजनं किम् अस्ति? रामशब्दः अस्ति खलु, तस्य तृतीयाविभक्तेः बहुवचनं भवद्भिः श्रुतं खलु। किं भवति? रामैः। कथं तत्र स्थितिः? रामशब्दात् कः प्रत्ययः क्रियते? भिस् प्रत्ययः क्रियते। राम भिस्। भिसः स्थाने कः आदेशः क्रियते? ऐस् इति आदेशः क्रियते। कः स्थानी? भिस्। कः आदेशः? ऐस्। तर्हि अत्र भिस् कः वर्तते? सुप् वर्तते। सुपि अन्तर्भवति खलु, अतः भिस् इति सुप् वर्तते। अतः आदेशः स्थानिवत् स्यात्। आदेशः कः? ऐस्। ऐस् स्थानिवत् भवति, नाम भिस् वत् भवति। भिसः कः धर्मः? सुप् धर्मः। अतः तस्य सः सुप् धर्मः आदेशे अपि भवति, नाम आदेशः स्थानिवत् भवति, नाम आदेशः भिस्वत् भवति। भिस् कः? भिस् अस्ति सुप्। अतः सुप् धर्मः इदानीम् आदेशे अपि भवति। कस्मिन्? ऐस् इत्यस्मिन् आदेशे अपि सुप् धर्मः भवति। किमर्थं तत्र सुप् धर्मः अपेक्षितः? यतः राम ऐस् मेलनेन किं जायते? रामैः। रामैः इत्यस्य सुबन्तत्वं यथा स्यात्। सुबन्तत्वं किमर्थम् अपेक्षितं? तस्य पदत्वं यथा स्यात्। पदत्वं केन उच्यते? सुप्तिङन्तं पदं संज्ञाप्रकरणे अस्माभिः पठितम् एव। एवं किल? अतः रामैः इत्यस्य पदत्वं स्यात्। पदत्वं च तदा एव सम्भविष्यति यदा ऐस् इति आदेशे अपि सुप्त्वं भविष्यति। ऐस् इति आदेशे सुप्धर्मः तदा एव भविष्यति यदा तत्र स्थानिवद्भावः तत्र भविष्यति। नाम ऐस् नाम भिस् इति स्थानिनः धर्मः यदा ऐस् इति आदेशे यदा सङ्क्रान्तः भविष्यति, तच्च स्थानिवद्भावेन एव सेत्स्यति। स्थानिवद्भावः तत्र केन भविष्यति? स्थानिवदादेशो नल्विधौ इत्यनेन भविष्यति। एवं खलु? अतः एवं रीत्या रामैः इत्यादीनां पदत्वसम्पादनाय ऐस् इत्यादीनाम् आदेशानां स्थानिवद्भावः अपेक्षितः। स्थानिवत् ते भवन्तु। साक्षात् स्थानिवत् द्रष्टुं न ते भवन्ति, परन्तु स्थानिनः सर्वोऽपि धर्मः आदेशे तत्र भवति। स्थानिनः कः धर्मः? सुप् धर्मः। स च सुप् धर्मः भिसि अपि अन्तर्भवति, क्षन्तव्य ऐसि अपि अन्तर्भवति। अतः एव ऐस् अपि यदा सुप् सम्पद्यते तदा तस्य सुबन्तत्वं भवति। कस्य? रामैः इत्यस्य। अन्यथा ऐस् इति आदेशः यः, सः तु एकविंशत्यां सुप्सु न पठितः। एकविंशत्यां सुप्सु न पठितः इति कृत्वा सुबन्तत्वं न स्यात्। कस्य? रामैः इत्यस्य। परन्तु तस्यापि सुबन्तत्वं भवति। कुतः? स्थानिवद्भावेन। एवं खलु? एतदर्थं तत्र उच्यते आदेशः स्थानिवत् स्यात्। परन्तु न अल्विधौ। अत्र अल्विधिः नास्ति। क्व? भिसः आदेशः अल्विधिः नास्ति, अत्र अनल्विधिः वर्तते। कुतः? अल्विधिः नाम इत्यनेन किम् अवगतं भवद्भिः? एकं वर्णम् अल् नाम वर्णपर्यायः। एकं वर्णम् आदाय यत्र विधिः प्रवृत्तः सः विधिः अल्विधिः। अत्र तु भिस् इति समुदायः वर्तते, अलां समुदायः वर्तते। एकः अल् नास्ति अत्र। एकः अल् नास्ति इति कृत्वा एव अत्र अल्विधिः नास्ति, अनल्विधिः वर्तते। अनल्विधौ तु स्थानिवद्भावः भवितुमर्हति। यत्र एकः अल्विधिः वर्तते तत्र स्थानिवद्भावः न भवति। नाम न अल्विधौ, नाम एकम् अलम् आश्रित्य यत्र विधिः जातः वर्तते तत्र स्थानिवद्भावः न भवति। बहून् अलं नाम स्थाने यत्र बहु अल्वान् वर्तते तस्य स्थाने यः आदेशः सः आदेशः स्थानिवद् भवति। सुधी उपास्यः इत्यत्र तु
ई स्थाने य कृतः सः ई एकः अल् अतः अल्विधिः तत्र वर्तते। अल्विधिः तत्र वर्तते इति कृत्वा स्थानिवद्भावः तत्र न भवति, नाम य ईवत् न भवति इति इत्यर्थः। इति सूत्रार्थः मया तत्र, नाम स्थानिवद्भावस्य प्रयोजनं मया भवतां कृते दर्शितं। तच्च सुधी उपास्यते तत्र ई स्थाने य इति अल्विधौ न भवति इति भवतां कृते सारल्येन उक्तं। कुतः? यथा अल्विधिः वर्तते। अपि च एतदपि भवतां बुद्धौ मया स्थापयितुं यत्नः कृतः अथवा अस्माभिः अवगन्तुम् एषः प्रयासः कृतः, अवगतञ्च इति अहं भावयामि। नाम अल्विधिः कः इति, एकम् अलं नाम एकं वर्णम् आश्रित्य कृतः यः विधिः सः अल्विधिः। सुधिः उपास्य इत्यत्र एकम् ईकारम् आदाय य इति आदेशविधिः कृतः, यणविधिः कृतः। यत्र तु एकम् एव वर्णम् आदाय विधिः नास्ति, आदेशः नास्ति, तत्र अल्विधिः नास्ति इत्येव चिन्तनीयं। यथा भिसः स्थाने ऐस्, भिस् इति वर्णसमुदायः वर्तते, न तु एकः कश्चन विधिः वर्तते। अतः तत्र अल्विधिः नास्ति, अनल्विधिः वर्तते। अतः अनल्विधौ स्थानिवद्भावः भवति, अल्विधौ तु स्थानिवद्भावः न भवति इति अस्माभिः स्पष्टता प्राप्ता। एषा स्पष्टता अत्रैव दृढा भवतु बुद्धौ, ततः परमेव वयं व्याख्यायां प्रवेक्ष्यामः। भवतु। एवञ्च एतावता श्रुतः यः विषयः अस्माभिः, सः एव विषयः इदानीं व्याख्यायां पठिष्यते, सूक्ष्मतया पठिष्यते। तत्र एकैकः अपि विचारः अस्माभिः तत्र श्रोतव्यः, जागरूकतया श्रोतव्यः। सारल्यार्थं, भवतां सारल्यार्थं मया आदौ एव तत्र स्थानिवद्भावस्य प्रयोजनम् उक्तं रामैः इत्यादिषु प्रयोगेषु। अपि च स्थानिवद्भावः क्व न भवति इति च मया सामान्येन भेदः भवतां पुरतः उपस्थापितः। पुनः एकवारम् अत्र आवर्तयन्नस्मि। अल्विधौ स्थानिवद्भावः भवति, यत्र अल्विधिः नास्ति तत्र स्थानिवद्भावः न भवति इति सूत्रेण उच्यमानम् अस्ति। तावदेव। अल्विधिः नाम यत्र स्थानी एकवर्णपर्यायः एव भवति, तस्य स्थाने कश्चन आदेशादिकं विहितं भवति, तत्र अल्विधिः इति ज्ञातव्यम्। अल्विधिः यत्र न भवति तत्र नाम यत्र एकः अल् न, परन्तु अलां समुदायः भवति। एकः अल् न, परन्तु बहवः अलः भवन्ति। तादृश बहुहल्वतः स्थाने यत्र अथवा बहवः अल् यस्मिन् स्थानीनि भवन्ति, तस्य स्थाने यत्र आदेशः कृतः भवति तत्र तु स्थानिवद्भावः भवति एव। तत्र तु आदेशः स्थानिवद् भवत्येव। तस्य अस्माभिः उदाहरणं दृष्टं। तत्र इदं रामैः इति। अल्विधौ स्थानिवद्भावः न भवति इत्यस्य उदाहरणम् अस्माभिः पठ्यमानं वर्तते। नाम शुद्ध्य उपास्यः इत्यत्र शुद्धय उपास्यः। अत्र आदौ प्राप्तिः भवति, स्थानिवद्भावस्य प्राप्तिः भवति, आदेशः स्थानिवत् स्यात्, परन्तु निषेधः अपि अस्मिन्नेव सूत्रे वर्तते। नाम अनल्विधौ न, अर्थात् न तु स्थान्यलाश्रयविधौ इति तस्य अर्थः कृतः। अस्तु, तर्हि इदानीं व्याख्यां प्रविशामः। एतावत्पर्यन्तं भवद्भिः सामान्येन सरलतया सूत्रस्य उदाहरणेषु प्रवृत्तिः श्रुता स्यात्। अग्रे अत्र दीर्घा यात्रा अस्माभिः कर्तव्या वर्तते। अतः अवधानेन इदानीं व्याख्यायाः वचनानि अपि श्रोतव्यानि। किं कथयति? गुरुस्थानापन्ने गुरुपुत्रादौ स्थानापत्या तद्धर्मलाभः लोकतः सिद्धः इति। नाम स्थानिवद्भावव्यवस्था एषा लोके अपि दृश्यते। आदेशः स्थानिवत् स्यात् इति एतादृशी व्यवस्था नाम लोके अपि दृश्यते। यथा किमुच्यते? गुरुस्थानापन्ने, नाम गुरुस्थानं प्राप्तवान् भवति यः, कः? गुरुपुत्रः। गुरोः यः पुत्रः भवति सः। तादृशगुरुपुत्रादौ, आदिशब्देन तत्र अन्येपि भवितुम् अर्हन्ति। गुरोः कश्चन शिष्यः वा, सः अस्माकं गुरुः भवति, तथा वा।
तस्मिन् अपि वयं गुरुभावमेव पश्यामः। अग्रे कथ्यते स्थान नाम गुरुपुत्रादौ स्थानापत्या नाम गुरोः यत् स्थानं तस्य स्थानस्य आपत्तिः नाम गुरोः स्थानस्य आपत्तिः आपत्तिः नाम प्राप्तिः गुरुपुत्रे अपि भवति। अस्माकं कृते गुरोः स्थानं यद् भवति तत् स्थानं वयं गुरुपुत्रे अपि पश्यामः। कदा? परन्तु गुरुस्थानापन्नः यदि गुरुपुत्रः भवति तदा एव, नाम गुरोः यावत् सामर्थ्यम् अथवा गुरुणा यावत् विद्या अधीता अर्जिता तद्विद्यासाम्यं यदि तत्पुत्रे अपि भवति तर्हि अस्माकं गुरुपुत्रादौ नाम गुरुपुत्रे अपि सैव दृष्टिः भवति, या दृष्टिः गुरौ भवति अथवा यत् सम्माननं गुरौ भवति तदेव सम्माननं गुरुपुत्रे अपि भवति अस्माकम्। एवं खलु? तर्हि किमुच्यते? गुरुस्थानापन्ने गुरुपुत्रादौ स्थानापत्या नाम स्थानापत्या नाम स्थानस्य आपत्या आपत्या नाम प्राप्त्या इति उक्तमेव। एवं खलु? नाम गुरोः तदेव गुरोः स्थानं पुत्रः गृह्णाति इति इत्यर्थः। तद्धर्मलाभः लोकतः सिद्धः। तद्धर्म नाम तस्य धर्मलाभः। एवं खलु? नाम वयं तस्य धर्मस्य लाभं नाम प्राप्तिं कुर्मः यथा लोके तद्वद् अत्रापि शास्त्रे अपि भवति इति। एवं खलु? गुरुः यदा न भवति, एवं किल? यतः मानवः अनित्यः नाम मानवशरीरम् अनित्यं, पारमार्थिकदृष्ट्या तु नित्यं नित्यतामेव भजते। एवं किल? गुरुः यदा स्वर्गं गच्छति अथवा सः न तिष्ठति अस्मिन् लोके तदा तस्य पुत्रस्य सकाशात् वयं गुरोः शुश्रूषया यद्धर्मार्जनं कुर्मः तद्धर्मार्जनं गुरुपुत्रस्य शुश्रूषया अस्माभिः क्रियते इति लोके दृश्यते। सः एव आदरभावः अस्माकं गुरुपुत्रे अपि भवति। तर्हि अभिप्रायः कः? गुरोः स्थाने कः आगतः? तस्य पुत्रः। समीचीनं। येन तस्य पुत्रात् अस्माभिः किं स्वीक्रियते? नाम धर्मस्य प्राप्तिः क्रियते। एवं खलु? तद् उक्तं खलु तद्धर्मलाभः इति उच्यते। धर्मस्य कीदृशस्य धर्मस्य प्राप्तिः क्रियते? यस्य धर्मस्य प्राप्तिः अस्माभिः अस्माकं गुरोः सकाशात् क्रियते स्म इत्यर्थः। गुरुः यथा अस्मान् धर्मम् उपदिशति स्म तद्वद् एव एषः गुरुपुत्रः अपि अस्माकं कृते धर्मम् उपदिशति। अतः तद्धर्मलाभः अस्माभिः गुरोः स्थाने यः आगतः पुत्रः अथवा गुरोः स्थानं गृहीतं येन तस्य पुत्रेण तस्य सकाशात् अस्माभिः स्वीक्रियते सः धर्मः। एवं खलु? तद्वद् अत्रापि नाम व्याकरणे अपि स्थानीयः तस्य स्थाने विहितः यः आदेशः तस्मिन् आदेशे स्थानिधर्मः लब्धः भवति इत्यर्थः। अथवा तस्मात् आदेशात् स्थानिनः धर्मः अपि अस्माभिः प्राप्तः भवति इत्यर्थः। एवं किल? अतः नाम लोकतः सिद्धः अस्ति एषः विषयः। तत्र गुरुपुत्रस्य च तत्र दृष्टान्तं गुरुपुत्रयोः दृष्टान्तम् अत्र दत्तवान् अस्ति। एषः व्याख्याता स्वपक्षात् न यच्छन्नस्ति एतं दृष्टान्तं भाष्ये उक्तम् अस्ति। महाभाष्यकारः तत्र कथयति स्थानिकार्यम् आदेशे अतिदिश्यते गुरुवत् गुरुपुत्रे यथा इति उच्यते। तस्य इदं व्याख्यानं नाम गुरुवत् गुरुपुत्रे यथा तत्र गुरोः स्थानं गुरुपुत्रे अतिदिश्यते लोके तद्वद् अत्र शास्त्रे अपि इत्यर्थः। शास्त्रे अपि स्थानीयः भवति तस्य स्थाने यः आगतः आदेशः तस्मिन् स्थानिधर्मः अतिदिश्यते। यद्यपि तत्सत्यं पुत्रः गुरुः न गुरुपुत्रः गुरुः न गुरुः गुरुरेव गुरुपुत्रः गुरुपुत्रः एव, परन्तु
तस्य दिवङ्गते सति वा अथवा गुरोः असामर्थ्ये सति वा अथवा गुरोः क्वचित् अन्यत्र देशे गते सति वा तस्य पुत्रः यः वर्तते येन गुरोः स्थानं स्वीकृतं तस्मिन् पुत्रे गुरुधर्माः सङ्क्रान्ताः भवन्ति यथा लोके तद्वद् अत्रापि तद्वत् शास्त्रे अपि इति किञ्चन निदर्शनम् अथवा दृष्टान्तः अत्र दत्तः तावदेव। अग्रे कथयति कुशादिस्थानापन्नेषु शरादिषु च वैदिकन्यायसिद्धः। अस्माभिः पठितं खलु तत्र आभिचारेष्टौ क्वचित् तत्र शराणां दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति एवं खलु। नाम तत्र प्रस्तरणं नाम स्थापनीयाः आसन् वस्तुतः कुशाः, परन्तु यागविशेषेषु कुशानां स्थाने तत्र शराः नाम कुशानां प्रसङ्गे शराः प्रयुज्यन्ते, शराणां प्रस्तरणम् अथवा शरैः प्रस्तरणं क्रियते वेदे। तर्हि तत्र कुशाधर्मः यः वर्तते, कुशानां यः धर्मः वर्तते सः धर्मः शरेषु अतिदिश्यते वस्तुतः। यद्यपि कुशानाम् अपेक्षा अस्ति यागे, तथापि कुशाः न तत्र प्रस्तार्यन्ते, शराः एव प्रस्तार्यन्ते, एवं किल। अतः शराः यद्यपि तत्र वर्तन्ते, परन्तु कुशानां धर्मः तेषु शरेषु अतिदिश्यते इत्यर्थः। इति वैदिकन्यायसिद्धः। नाम एवं रीत्या वैदिकयागेषु यथा दृश्यते तद्वत् अत्र व्याकरणशास्त्रे अपि स्वीक्रियते। नाम यथा तत्र कुशाधर्मः शरेषु भवति, कुशाधर्मं शरेषु अतिदिश्य अथवा शरेषु अध्यारोप्य यागकर्माणि क्रियन्ते, तद्वद् अत्र शास्त्रे अपि स्थानीयः वर्तते तस्य स्थानिनः तत्र यः धर्मः तस्य अध्यारोपः आदेशे भवति इत्यर्थः, एवं खलु। परन्तु पूर्वम् इदमपि उक्तमासीत्, भवन्तः चिन्तयेयुः, भवन्तः स्मरेयुः आद्यन्तौटकितो इति पठनवेलायां मित्रवदागमाः भवन्ति, शत्रुवदादेशाः भवन्ति। लोके कदाचित् तथा न दृश्येत। गुरुपुत्रः गुरोः शत्रुः न भवति, तस्य स्थाने सः आगतः तत् सत्यं, परन्तु शत्रुः न भवति। अतः सर्वात्मना अपि दृष्टान्तस्य अत्र समानता अस्ति इति मा चिन्तयन्तु। गुरुपुत्रः गुरुम् अपाकृत्य नागच्छति, एवं खलु। आम् अस्तु, शराः कदाचित् कुशान् अपाकृत्य एव आगच्छन्ति, नाम कुशाः नापेक्षिताः तत्र, तस्मिन् यागे शराः एव अपेक्षिताः, नाम कुशानां प्रसङ्गे शराः अपेक्षिताः इति तादृशः अर्थः तत्र, एवं किल। अत्र व्याकरणशास्त्रे तु सर्वथा स्थानिनम् अपाकृत्य एव आदेशः तिष्ठति इत्यपि चिन्तनीयम्, इत्यपि स्थापनीयं बुद्धौ। न लोकेपि यद्यपि तथा एव भवति, कस्यचित् स्थाने कोऽपि आगच्छति यदि, तर्हि यः तत्र पूर्वम् आसीत् तेन ततः अपसर्तव्यमेव भवति खलु, अन्यथा सः तस्य स्थाने कथम् आगच्छेत्। नाम समानता अस्ति एव, परन्तु तावत् नाम शत्रुवदादेशाः भवन्ति इति लोके सर्वथा तथा नास्ति। अतः व्याकरणशास्त्रे तु तं स्थानिरूपं वर्णम् अपाकृत्य एव आदेशरूपः वर्णः आगत्य तिष्ठति इत्यर्थः, एवं खलु। परन्तु दृष्टान्ततया किञ्चित् साम्यम् अस्ति। अतः एते दृष्टान्ताः लोकादपि अथवा वेदादपि अत्र उद्धृत्य स्थाप्यन्ते। नाम यथा लोके अथवा वेदे तद्वद् अत्र व्याकरणशास्त्रेपि व्यवस्था आश्रीयते इत्यर्थः इति भाष्ये उक्तम् अस्ति। अग्रे कथयति इह तु शास्त्रे स्वं रूपं शब्दस्य इति वचनात् स्थानि धर्माः आदेशेषु न प्राप्नुयुः इति तत्प्राप्त्यर्थं स्थानिवदादेशः इति आरब्धम् इति। स्वं रूपं शब्दस्य शब्दसंज्ञा इति अस्माभिः पठितमेव, वयं जानीमः न वा। तर्हि शब्दस्य स्वकीयं रूपमेव गृह्यते न वा, न तु तस्य अर्थः न च पर्यायशब्दः इति उक्तं खलु पूर्वम् अस्माभिः प्रतिपादितं। तर्हि तद्विषये एव कथयति अत्र। नाम स्वं रूपं शब्दस्य इति वचनात्
स्थानिधर्माः आदेशेषु न प्राप्नुयुः। तर्हि स्थानिधर्माः ये वर्तन्ते ते आदेशेषु कथं प्राप्नुयुः यदा नियमः कृतः एव वर्तते? किं शब्दस्य स्वकीयं रूपमेव गृह्यते। तर्हि इ इति उक्तः यदि सुधी इत्यत्र, सुधी उपास्य इत्यत्र धकारोत्तरवर्ती इ इति यदि उक्तः, तर्हि तस्य स्वस्यैव रूपस्य ग्रहणं भवति सर्वथा। तस्य एव धर्मस्य, तस्य एव अचधर्मस्य तत्र ग्रहणं भवति, अच्त्वेनैव ग्रहणं भवति। अतः सः अचधर्मः अथवा ते स्थानि, तस्य स्थानिनः यः धर्मः वर्तते, कः अच्त्वम् अथवा स्वरत्वं, तद् आदेशे यकारे आरोपयितुं न शक्यते। कुतः? यकारः यकारः, ईकारः ईकारः इति नियमः कृतः अस्ति पूर्वं। किं शब्दस्य एतद् स्वं रूपं शब्दस्य इति नियमः कृतः वर्तते। अतः यकारस्य व्यञ्जनधर्मः एव स्वीकर्तुं शक्यते, यत् तस्य स्वकीयं स्वरूपम् अस्ति वस्तुतः। हलि सः अन्तर्भवति इति हलि सः अन्तर्भवति इति कृत्वा, अतः सः यकारः ईधर्मम् आत्मनि आरोपयितुं न शक्नोति सर्वथापि इति नियमः कृतः वर्तते स्वं रूपं शब्दस्य आशब्दसंज्ञा। तर्हि यदि एषः अयम् अतिदेशविधिः अथवा इदम् अतिदेशविधानं यदि नारभ्येत, तर्हि स्थानिधर्माः आदेशेषु न प्राप्नुयुः स्वं रूपं शब्दस्य आशब्दसंज्ञा इति सूत्रवशात्। परन्तु स्थानिधर्माः आदेशेषु अपेक्षिताः सन्ति। कुतः? रामैः इत्यादीनां रूपाणां पदत्वसम्पादनाय। यतः स्थानिनः सुब्धर्मः यदा आदेशे आगमिष्यति ततः परमेव तस्य सुबन्तत्वं सम्पत्स्यते, नान्यथा। अतः स्थानिवद्भावः अपेक्षितः। यदि तु अयमारम्भः न स्यात्, नाम स्थानिवदादेशो नल्विधौ इति आरम्भः न यदि न स्यात्, तर्हि तु स्वस्य शब्दस्य स्वकीयं रूपं यद् वर्तते तस्यैव ग्रहणं भविष्यति। य इत्यस्य हल् रूपत्वं नाम व्यञ्जनरूपत्वमेव तस्य वर्तते, तस्य कदापि अज्रूपत्वं भवितुं नार्हति। तदपि भवतु क्वचित्, न प्रकृते तु निषेधः वक्ष्यते, परन्तु रामैः इत्यादिषु तदपि भवतु इति एतदर्थम् अस्य सूत्रस्य आरम्भः कृतः। तदेव अग्रे कथयति, स्थानिधर्माः आदेशेषु न प्राप्नुयुः तत्प्राप्त्यर्थं, नाम स्थानिधर्माः आदेशेषु प्राप्नुयुः इति एतदर्थं स्थानिवदादेशः इति आरब्धं। नाम स्थानिवदादेशो नल्विधौ इति सूत्रस्य आरम्भः कृतः वर्तते इत्यर्थः। एवं किल? अग्रे स्मारयति, स्थानं प्रसङ्गः इत्युक्तम्। प्रसङ्गः च कथं भवति तत्रापि अस्माभिः दृष्टान्तमुखेनैव अवगन्तव्यं भवति। तच्च अस्माभिः अवगतं विस्तरेण। क्व? षष्ठीस्थाने योग इत्यत्र। स्थानं प्रसङ्गः इत्युक्तम्। अग्रे उच्यते, स्थानी नाम कः? तां स्पष्टतां कुर्वन्नस्ति। यस्य स्थाने अन्यद् विधीयते तत् भवति स्थानी। यस्य स्थाने अन्यत् किमपि विधीयते तत् स्थानी भवति। अग्रे कथयति, येन विधीयमानेन अन्यत् प्रसक्तं निवर्तते सः आदेशः। नाम येन विधीयमानेन, नाम यस्य विधानं क्रियते तेन विधीयमान अन्यत्, नाम अन्यत् किमपि, नाम स्थानी एव प्रसक्तं नाम विद्यमानं निवर्तते, तस्य निवृत्तिः भवति, सः आदेशः भवति इति कथयन्नस्ति। इति नाम स्थानी कः भवति, आदेशः कः भवति इत्यनयोः व्यत्यासपूर्वकं स्पष्टतां कृतवान्। एवञ्च स्थानी कः भवति, आदेशः च कः भवति इति उक्त्वा ततः कथयति, स्थानिना तुल्यः स्थानिवत् इति। यः स्थानिना तुल्यः भवति सः स्थानिवत् भवति। तत्र कथयति अग्रे, तेन तुल्यं क्रिया चेद्वतिः, एवं भवति समग्रमपि सूत्रम् इति। वतिप्रत्ययः इति, वतिप्रत्ययः अत्र वर्तते स्थानिवत् इत्यत्र। एवं खलु? आदेशः स्थानिना तुल्यः भवति इति उच्यते।
यः आदेशः भवति सः स्थानिना तुल्यः भवति, स्थानी एव भवति इति नोच्यते, तत् स्मर्तव्यम्। इतोपि स्पष्टीकुर्वन् कथयति, स्थानी धर्मको भवति इति यावत्, नाम स्थानिधर्मः यस्य, स्थानिनः धर्मः यस्य सः स्थानिधर्मकः इति, एवं खलु? अथवा स्थानिधर्मः यस्य सः स्थानिधर्मकः इति, अथवा स्थानिधर्मवान् भवति सः इति अर्थः। एवं खलु? अग्रे यत्र अवधानं कर्तव्यं, यत्र च मया सूत्रार्थस्य सामान्यकथनवेलायामपि उक्तमासीत्, अल् इति वर्णपर्यायः। अल् इत्यनेन कः ग्राह्यः? कश्चन एकः वर्णः ग्राह्यः अल् इति। अल् इत्यनेन वर्णपर्यायः, नाम एकः अल् तत्र गृह्यते। समीचीनम्। अतः तमलं निमित्तीकृत्य क्रियमाणः विधिः अल् विधिः भवति इति। बहून् अलः निमित्तीकृत्य क्रियमाणः विधिः अनल् विधिः भवति इति स्मर्तव्यम्। अग्रे प्रयोजनाय भवति, सामान्येन अस्माभिः श्रुतमपि। अग्रे विधीयते इति विधिः। कः नाम विधिः इति चेत् विधीयते इति विधिः अर्थात् कार्यम् इति कथयति। अग्रे कथयति, अलाश्रयः विधिः अल्विधिः। अलाश्रयः विधिः नाम अल् आश्रयः वर्तते यस्य विधेः सः अलाश्रयः। अतः अलाश्रयविधिः अल्विधिः भवति। अल् नाम सूत्रे आगतः अल्विधिः इति, सूत्रे आगतम् अल्विधिः इति यत् पदं तस्य अत्र अर्थम् अथवा विग्रहादिकं कथयन् अस्ति। आदौ अल् नाम कः इति उक्तं, तदनन्तरं विधिः नाम कः इत्युक्तम्। अल् इति वर्णपर्यायः, नाम एकः वर्णः अल् इत्यनेन गृह्यते, यः कोऽपि वर्णः। यथा अकारादाः आरभ्य हल् इति सूत्रस्य लकारं यावत् सर्वेपि स्वराः सर्वाणि अपि व्यञ्जनानि अन्तर्भवन्ति, अतः। एवं खलु? अतः उक्तम् अलाश्रयः विधिः अल्विधिः न वा? न अल्विधिः अल्विधिः इत्युच्यते। अलाश्रयभिन्ने कार्ये कर्तव्ये इति प्रतीयमानः अर्थः। न अनल्विधिः इत्यस्य अर्थः कः? नाम अलाश्रयभिन्ने कार्ये कर्तव्ये, नाम अल् सदृशे एव परन्तु अल् भिन्ने कार्ये कर्तव्ये। नाम एकः अल् न, एकः वर्णः न अपेक्षितः, बहवः वर्णाः, बहून् वर्णान् आदाय यत्र तत्र कार्यं क्रियमाणं वर्तते सः अनल् विधिः इत्युच्यते। एवं खलु? इत्यस्ति। अलाश्रयकार्ये कर्तव्ये स्थानिवन्न भवतीति फलितम् इति। नाम अलम् आश्रित्य निमित्तीकृत्य यत् कार्यं क्रियते, यत्र कार्यं क्रियते तत्र स्थानिवत्, नाम स्थानिवत् भावः न भवति। नाम आदेशः यः वर्तते सः आदेशः स्थानिवत् न भवति इति फलितम् इति सूत्रार्थः लभ्यते। तच्च अस्माभिः दृष्टमेव। तत्र सुधी उपास्यः इत्यत्र ईकारस्य स्थाने य इति विधीयते। एवं खलु? इ इति एकः अल्, अतः तत्र अलाश्रयः विधिः वर्तते। नाम अलम् आश्रित्य तत्र तस्य स्थाने यणविधिः क्रियमाणः वर्तते। अतः अल्विधिः तत्र वर्तते। अतः अल्विधौ स्थानिवद्भावः न भवति। नाम अल्विधौ यः आदेशः वर्तते सः आदेशः स्थानिवद्भावं न प्राप्नोति इत्यर्थः। एवं किल? इति एतावदुक्त्वा इदानीम् अग्रे अलाश्रये कर्तव्यस्थानिवद्भावः न भवति इति यत् गतपङ्क्तिः या उक्ता तस्यां पङ्क्तौ अल्विधिः, तस्यां पङ्क्तौ अलाश्रये कार्ये कर्तव्ये इति अर्थः यस्मात् पदात् लब्धः। कस्मात् पदात् लब्धः? अल्विधिः इत्यस्मात् पदात् लब्धः। अतः तस्य
अग्रे विग्रहं वदिष्यति आदौ, अपि च अलाश्रये कार्ये कर्तव्ये स्थानिवद्भावः न भवति, अर्थात् अल्विधौ स्थानिवद्भावः न भवति इत्यस्य अग्रे उदाहरणानि कथयिष्यति। यद्यपि एकम् उदाहरणं तु अत्र अस्माकं पुरतः अस्ति एव, सूधय उपास्यः इत्यत्र यः य इति आदेशः कृतः सः स्थानिवत् न भवति। स्थानिवत् यदि सः स्यात् तर्हि तु तत्र य इति वर्णः यः तस्य अच्त्वं स्यात्, अच्त्वात् अनचि च इत्यस्य प्रवृत्तिः न स्यात्, परन्तु तथा न। अत्र स्थानिवद्भावः एव न भवति। कुतः? अनल्विधौ इति निषेधात्। नाम अल्विधौ स्थानिवद्भावः न भवति इति, अत्र च अल्विधिः वर्तते इति एतदर्थम्। इति एकम् उदाहरणं तु अस्माभिरेव कृतं वर्तते, परन्तु इतः अग्रे किं कथयिष्यति इति चेत् तत्र अल्विधिः इत्यस्य यावन्तः विग्रहाः भवन्ति, चतुर्धा विग्रहः अस्माभिः पदपरिचयसमये श्रुतः। तत्र चतुर्धा विग्रहं प्रदर्शयति, अधुना प्रदर्शयिष्यति ग्रन्थकारः। तं चतुर्धा विग्रहं प्रदर्श्य प्रतिविग्रहम् उदाहरणं प्रदाय अस्माकं कृते बोधयिष्यति। अतः अस्माभिः प्रतिविग्रहम् उदाहरणम् आदाय तत्र अवगमनाय प्रयत्नः कर्तव्यः अस्ति। एवं खलु? अतः तत्र अग्रे कथयति, किं कथयति? अलाश्रय इति सामान्यवचनात् अलाविधिः, अलः परस्य विधिः, अलो विधिः, अलिविधिश्चेति सर्वसङ्ग्रहः इति। एवं वा न वा? नाम अल्विधिः इति श्रूयते खलु? अल्विधिः नाम अलाश्रयविधिः अल्विधिः इत्युक्तं खलु? नाम अलम् आश्रित्य प्रवृत्तः यः विधिः, तत्रापि अलं नाम एकं वर्णम् आदाय प्रवृत्तः यः विधिः सः अल्विधिः, वा न वा? एवं तर्हि तत्र अल्विधिः इति कथञ्चिदपि तत्र समासः भवितुम् अर्हति खलु? अतः तत्र चतस्रः विभक्तीः आश्रित्य, पूर्वपदे चतस्रः विभक्तीः आश्रित्य समासः क्रियते, तत्पुरुषसमासः क्रियते। अलाविधिः अल्विधिः, एवं खलु? तृतीया तत्पुरुषः भवति। अलः विधिः अर्थात् अलः परस्य विधिः, परस्य तत्र पञ्चमी श्रवणेन अर्थः आयाति। अलः विधिः अल्विधिः भवति, एवं खलु? तत्रापि पञ्चमी तत्पुरुषः, एवं खलु? तत्पुरुषस्य एव कश्चन भेदः। एवं षष्ठ्यन्ततया अपि विग्रहः भवति। अलः विधिः अल्विधिः। सप्तम्यन्ततया अपि विग्रहः भवति। अलिविधिः अल्विधिः इति सर्वसङ्ग्रहः। नाम एवं रीत्या अत्र सर्वासां विभक्तीनाम् अथवा सर्वविधविग्रहस्य अत्र सङ्ग्रहः भवति। यद्यपि अन्याः अपि विभक्तयः अवशिष्टाः वर्तन्ते न, एवं किल? द्वितीया विभक्तिः अपि वर्तते, एवञ्च चतुर्थी अपि विभक्तिः वर्तते, एवञ्च अन्यास्तु जाताः। चतस्रः विभक्तयः अत्र परिगणिताः किल? तर्हि प्रथमा विभक्तिः अवशिष्टा, द्वितीया अवशिष्टा, चतुर्थी च अवशिष्टा, एवं खलु? एवं खलु? तर्हि अल्चासौ विधिश्च एवं रीत्या विग्रहे स्वीकारे प्रयोजनं नास्ति, यतः तस्य उदाहरणं न दृश्यते। अलं विधिः इति सङ्गतिः न भवति, वाक्यस्य सङ्गतिः न भवति। द्वितीया कथं तत्र? एवञ्च चतुर्थी अले विधिः इति तादर्थ्यचतुर्थ्याः अपि उदाहरणाभावात् तथा अत्र विग्रहः न क्रियते। अत्र चतुर्विध एव विग्रहः क्रियते। सर्वसङ्ग्रहः नाम सर्वशब्देन तत्र एषः चतुर्विधः एव विग्रहः गृह्यते। समीचीनम्। अयं चतुर्विधः विग्रहः कुतः दर्शितः इति चेत् पूर्वम् अन्तिमां पङ्क्तिम् इतः प्राक्तनपङ्क्तिं किम् उक्तवान्, काम् उक्तवान् इति चेत् अलाश्रयकार्यकर्तव्ये स्थानिवन्न भवति इति यदुक्तं, तर्हि तत्र अल्विधिः इत्यस्य चतुर्धा यः विग्रहः
सम्पन्नः तत्र कथम् अलाश्रयकार्याणि भवन्ति इति अग्रे उदाहरणमुखतया अस्माकं कृते कथयिष्यति व्याख्याता। अद्य तावत् एतावदेव भवतु। भवन्तः एतावत्पर्यन्तं चर्चितं विषयम् एतं सम्यक्तया दृढीकृत्य आयान्तु, पौनः पुण्येन पठन्तु। ततः अग्रे वयम् अग्रिमस्य पाठस्य आरम्भं करिष्यामः। नाम स्थानिवद्भावस्य सूत्रस्य विचारः, अवशिष्टः विचारः अग्रिमे पाठे भविष्यति। अतः महती अत्र यात्रा काचित् वर्तते, अतः भवन्तः तत्र सावधानाः सन्तः एतावत्पर्यन्तं यत् पठितं तद् दृढीकुर्वन्तु। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अच्सन्धिप्रकरणस्य एषः चतुर्थः पाठः अत्र सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।